बिन्दु संयुक्तं नित्यं ध्यायन्ति योगिनः। कामोदं मक्षन्दं चैव ओंकाराय नमो नमः। नमन्ति ऋषयः देवा नमन्तपसरसङ्गाणा नरा नमन्ति देवेशं नकाराय नमो नमः। महादेवं महात्मानं महाध्यानपरायणं महापापहरं देवं मकाराय नमो नमः। शिवं सन्तं जगन्नाथं लोकानुग्रहकारकं शिवमेकपदं नित्यं शिकाराय नमो नमः। बाहुनं वृषभयस्य वासुकिकण्ठभूषणं वामे शक्तिधरं देवं वाकाराय नमो नमः। यत्रो यत्रो स्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां यकाराय नमो नमः। षडक्षरमिदं स्तोत्रं जपठेत् शिवसन्निधौ शिवो लोकं वाप्नोति शिवेन सह मोदते। इति श्रीरुद्रयामले शिवषडक्षरस्तोत्रं सम्पूर्णम्। ओंकारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः। कामोदं मक्षन्दं चैव ओंकाराय नमो नमः। नमन्ति ऋषयः देवा नमन्तपसरसङ्गाणा नरा नमन्ति देवेशं नकाराय नमो नमः। महादेवं महात्मानं महाध्यानपरायणं महापापहरं देवं मकाराय नमो नमः। शिवं सन्तं जगन्नाथं लोकानुग्रहकारकं शिवमेकपदं नित्यं शिकाराय नमो नमः। बाहुनं वृषभयस्य वासुकिकण्ठभूषणं वामे शक्तिधरं देवं वाकाराय नमो नमः। यत्रो यत्रो स्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां यकाराय नमो नमः। षडक्षरमिदं स्तोत्रं जपठेत् शिवसन्निधौ शिवो लोकं वाप्नोति शिवेन सह मोदते। इति श्रीरुद्रयामले शिवषडक्षरस्तोत्रं सम्पूर्णम्। ओंकारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः। कामोदं मक्षन्दं चैव ओंकाराय नमो नमः। नमन्ति ऋषयः देवा नमन्तपसरसङ्गाणा नरा नमन्ति देवेशं नकाराय नमो नमः। महादेवं महात्मानं महाध्यानपरायणं महापापहरं देवं मकाराय नमो नमः। शिवं सन्तं जगन्नाथं लोकानुग्रहकारकं शिवमेकपदं नित्यं शिकाराय नमो नमः। बाहुनं वृषभयस्य वासुकिकण्ठभूषणं वामे शक्तिधरं देवं वाकाराय नमो नमः। यत्रो यत्रो स्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां यकाराय नमो नमः। शरक्षरमिदं स्तोत्रं जपठेत् शिवसन्निधौ शिवो लोकं वाप्नोति शिवेन सह मोदते। इति श्रीरुद्रयामले शिवषडक्षरस्तोत्रं सम्पूर्णम्। ओंकारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामोदं मक्षन्दं चैव ओंकाराय नमो नमः। नमन्ति ऋषयः देवा नमन्तपसरसङ्गाणा नरा नमन्ति देवेशं नकाराय नमो नमः। महादेवं महात्मानं महाध्यानपरायणं महापापहरं देवं मकाराय नमो नमः। शिवं सन्तं जगन्नाथं लोकानुग्रहकारकं शिवमेकपदं नित्यं शिकाराय नमो नमः। वाहनं वृषभयस्य वासुकिकण्ठभूषणं वामे शक्तिधरं देवं वाकाराय नमो नमः। यत्रो यत्रो स्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां यकाराय नमो नमः। षडक्षरमिदं स्तोत्रं जपठेत् शिवसन्निधौ शिवो लोकं वाप्नोति शिवेन सह मोदते। इति श्रीरुद्रयामले शिवषडक्षरस्तोत्रं सम्पूर्णम्। ओंकारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामोदं मक्षन्दं चैव ओंकाराय नमो नमः। नमन्ति ऋषयः देवा नमन्तपसरसङ्गाणा नरा नमन्ति देवेशं नकाराय नमो नमः। महादेवं महात्मानं महाध्यानपरायणं महापापहरं देवं मकाराय नमो नमः। शिवं सन्तं जगन्नाथं लोकानुग्रहकारकं शिवमेकपदं नित्यं शिकाराय नमो नमः। वाहनं वृषभयस्य वासुकिकण्ठभूषणं वामे शक्तिधरं देवं वाकाराय नमो नमः। यत्रो यत्रो स्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां यकाराय नमो नमः। षडक्षरमिदं स्तोत्रं जपठेत् शिवसन्निधौ शिवो लोकं वाप्नोति शिवेन सह मोदते। इति श्रीरुद्रयामले शिवषडक्षरस्तोत्रं सम्पूर्णम्। ओंकारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामोदं मक्षन्दं चैव ओंकाराय नमो नमः। नमन्ति ऋषयः देवा नमन्तपसरसङ्गाणा नरा नमन्ति देवेशं नकाराय नमो नमः। महादेवं महात्मानं महाध्यानपरायणं महापापहरं देवं मकाराय नमो नमः। शिवं सन्तं जगन्नाथं लोकानुग्रहकारकं शिवमेकपदं नित्यं शिकाराय नमो नमः। वाहनं वृषभयस्य वासुकिकण्ठभूषणं वामे शक्तिधरं देवं वाकाराय नमो नमः। यत्रो यत्रो स्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां यकाराय नमो नमः। षडक्षरमिदं स्तोत्रं यो पठेत् शिवसन्निधौ शिवो लोकं वाप्नोति शिवेन सह मोदते। इति श्रीरुद्रयामले शिवषडक्षरस्तोत्रं सम्पूर्णम्। ओंकारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामोदं मक्षन्दं चैव ओंकाराय नमो नमः। नमन्ति ऋषयः देवा नमन्तपसरसङ्गाणा नरा नमन्ति देवेशं नकाराय नमो नमः। महादेवं महात्मानं महाध्यानपरायणं महापापहरं देवं मकाराय नमो नमः। शिवं सन्तं जगन्नाथं लोकानुग्रहकारकं शिवमेकपदं नित्यं शिकाराय नमो नमः। वाहनं वृषभयस्य वासुकिकण्ठभूषणं वामे शक्तिधरं देवं वाकाराय नमो नमः। यत्रो यत्रो स्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां यकाराय नमो नमः। षडक्षरमिदं स्तोत्रं यो पठेत् शिवसन्निधौ शिवो लोकं वाप्नोति शिवेन सह मोदते। इति श्रीरुद्रयामले शिवषडक्षरस्तोत्रं सम्पूर्णम्।